ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र षष्ठः पाठः गतपाठः प्रवृत्तः। अस्मिन् षष्ठे पाठे आदौ तावत् अस्माभिः शकटं वहति इत्यर्थे शकट तत्र अनः वहति, वस्तुतः अनः शकटम् अनः वहति इत्यस्मिन् अर्थे अनड्वान् इति यत् प्रथमाविभक्तेः एकवचने रूपं साधितं तस्यापि नाम तत्र मूलशब्दः अनड्वाः इति तस्य तत्र आकारः यः श्रूयमाणः भवति सः आमागमद्वारा लब्धः भवति। तदर्थं चतुरङ्गहोरामुदात्तः इति सूत्रम् अस्माभिः पठितं। तेन आम् इति आगमः यः कृतः तद्विषये अस्माभिः तत्र ज्ञातं। तत्र उक्तं यत् अनयोः आम् स्यात् सर्वनामस्थाने परे स च उदात्तः इति। ततः नुमागमः अपि विहितः। यतः अनड्वान् इत्यत्र द्वितीयः यः नकारः श्रूयमाणः वर्तते सः नुमा लभ्यते, नुमः सकाशात् लभ्यते। अतः तत्र उक्तम् अस्य नुम् स्यात् सौ परे इति। अस्य नाम अनडुः इति शब्दस्य। ततः तत्र आमागमः अपि विहितः, नुमागमः अपि विहितः। ततः तत्र उक्तम् आत् इति अधिकारात् अवर्णात् परः अयं नुम् भवति। नाम अयं नुम् यः वर्तते सः अकारात् परतः एव आगत्य तिष्ठति। अतः विशेषविहितेनापि नुमा आम् न बाध्यते इति। विशेषतया विहितश्चेदपि एतेन नुमा अयं यः आम् वर्तते अस्य आमः विधानं बाधनं न क्रियते। यतोहि आम् एव यदि नास्ति तर्हि अस्मै नुमे अपि अवसरः न लभ्यते। तत्र आच्छीनद्योर्नुम् इत्यतः आत् इत्यस्य अनुवृत्तेः इति तत्र उच्यते। अग्रे उक्तम् अमा च नुम् न बाध्यते। नाम तत्र अं सम्बुद्धौ इति अग्रे अस्माभिः पठिष्यते। तेनापि अस्य नुमः बाधः न क्रियते। यतः अकारात् परतः एव नुम् भवितुमर्हति इति कृत्वा तत्र अमम् एव प्रबाध्य यदि नुम् तत्र प्रवर्तयितुम् इच्छेत्, प्रवर्तितुम् इच्छेत् तर्हि तस्य स्थाने नाम तस्य तत्र उपस्थित्यर्थं क्लेशः अस्ति। तस्य उपस्थितिरेव न स्यात्। तस्य अनडुः इति शब्दे किमपि स्थानम् एव न लभ्येत। यतः अकारात् परतः अयं नुम् भवति इत्युक्तम् एव खलु आमः अनुवृत्त्याः इति। तद्वत् अमः नुमः च मध्ये अपि अयं विषयः समानः एव भवति इति अस्माभिः तत्र पठितं। ततः तदनन्तरम् अस्माभिः तत्र कश्चन पक्षः पठितः। आमानं न बाध्यते इति पाठः अपि क्वचित् दृश्यते। अस्माभिः तावत् अमानं न बाध्यते इति पाठः दृष्टः, परन्तु क्वचित् आमानं न बाध्यते इत्यपि पाठः दृश्यते। तत्र व्याख्यात्रा उक्तं यत् ननु सावनडुः इति नुम् विधौ आत् इति आवर्ततान्नाम तथापि आम् उपजीवकत्वं नुमो न लभ्यते। अनडुहि नुमो नकाराकारात् परत्वे अपि आदित्यनुवृत्तेः अविरोधः इति चेत् मय्वम्। सावनडुः इति नुम् विधौ मित्वात् अन्त्यात् अचः इत्युपस्थितं। तत्र च आत् इति
अनुवृत्तम् अन्वेति। ततश्च अनुडिः अनुडुः नाम अनुडुः इति शब्दे यः अन्त्यरूपः अवर्णः तस्मात् परः नुमिति लभ्यते। नकाराकारस्तु नैवं विधः इति आम् उपजीवकत्वं नुमो निर्बाधमेव। एवं सम्बुद्धौ अमुपजीवकत्वमपि ज्ञेयं। क्वचित् पुस्तके आमा च नुं न बाध्यते इति पठ्यते। तत्र इयं योजना नाम तदर्थम् इदम् उच्यते इति एकः विचारः। तदनन्तरं बफ्फनड्वाङ्गी इत्यत्र अस्माभिः वस्तुतः विचारः गतपाठस्य अन्ते क्रियमाणः आसीत्। बफ्फनड्वाङ्गी इति यः विचारः आरब्धः आसीत् तद्विचारसम्बन्धिनीः पङ्क्तीः पुनः पठन् अहम् अग्रे एतद् नाम ताः पङ्क्तीः पठामि। ततः अग्रे वयं गमिष्यामः। कथयति ननु बफ्फनड्वाङ्गी कुलानि इत्यत्र नपुंसकस्य झरचः इति नुमपेक्षया परत्वात् आं स्यात्। एवं किल कृते तु आमि पुनर्नुं न भवति। कुतः कथयति विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न्यायादिति भावः। एवं खलु सकृद्विप्रतिषेधेन यद्बाधितं तद्बाधितमेव इति काचित् परिभाषा भवति। नाम एकवारं यस्य बाधः कृतः तस्य बाधः भवत्येव, पुनः यस्य बाधः कृतः तस्य पुनः उन्मज्जनम् अथवा तस्य पुनः उत्पत्तिः अथवा उत्थानं न भवति। अयञ्च विचारः क्व प्रवर्त्यमानः वर्तते बफ्फनड्वाङ्गी इत्यत्र। तर्हि नुमं प्रबाध्य आम् एव प्रवर्तेत। तर्हि बफ्फनड्वाङ्गी इत्यत्र वा इत्यत्र यः नुमः सकाशात् लब्धः वर्तते अनुस्वारः सः न लभ्येत। एवं खलु। अतः तत्र आदौ आं क्रियतां तदनन्तरं पुनः नुं क्रियताम् इति वक्तुं न शक्यते। यतः विप्रतिषेधे तुल्यबलविरोधे सति यस्य बाधः कृतः तस्य कृतः तावदेव, तस्य पुनः उत्पत्तिर्न भवति इति न्यायात् इत्यतः आमा च नुं न बाध्यते इति। नाम तत्र पाठान्तरं यदृश्यमानं वर्तते तत्र नाम आमा च नुं न बाध्यते तस्य प्रयोजनम् अथवा तस्य चारितार्थ्यम् इव अत्र किञ्चन उच्यमानं वर्तते इति भावः। समीचीनं। ततः एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं षष्ठः पाठः अस्य हलन्तपुल्लिङ्गप्रकरणस्य प्रवृत्तः। अधुना तावत् अस्माकं क्रमे अयम् अग्रे सप्तमः पाठः हलन्तपुल्लिङ्गप्रकरणस्य अस्य आरब्धः भवति। तत्र कथयति अग्रे पश्यामः। आमा च नुं न बाध्यते इति कथयति पुनः प्रसङ्गविज्ञानात् सिद्धम् इति क्वचित् विप्रतिषेधेन बाधितस्य पुनरुन्मेषाद् आमी कृते अपि नपुंसकस्य झलचः इति नुं निर्बाधः इति भावः। यदि आमा च नुं न बाध्यते इति पाठः क्रियेत तर्हि बफ्फनड्वाङ्गी इत्यत्र अपि तस्य प्रयोजनमस्ति। तादृशस्य पाठस्य तत्र प्रयोजनं तत्र दर्श्यते। एवं किल। यद्यपि हलन्तनपुंसकलिङ्गशब्दाः एतावता न पठिताः वर्तन्ते, परन्तु नपुंसकलिङ्गे विभक्तिकार्यस्य सामान्यं परिचयम् अस्माकम् अजन्तनपुंसकलिङ्गे प्रवृत्तं वर्तते। यतः तत्र जरसादेशपक्षे अपि अस्माभिः उदाहरणानि यानि साधितानि तेषाम् उदाहरणानां विषये अपि अस्माकं ज्ञानं तत्र वर्तते एव। समीचीनं। ततः अत्र किं कथयति पश्यन्तु। पुनः प्रसङ्गविज्ञानात् सिद्धं नाम प्रतिषेधे यद्बाधितं तद्बाधितमेव इति खलु उच्यते। यदि पुनः प्रसङ्गस्य विज्ञानं भवति नाम पुनः तस्य यः बाधितः भवति तस्य पुनः प्रसङ्गः यदि उपस्थितः भवति अथवा अपेक्षित प्रयोगस्य
साधनत्वं कर्तव्यं वर्तते अथवा सिद्धिः कर्तव्या वर्तते इति तत्सिद्धेः द्वारा नाम तस्य पुनः उन्मेषणेन अथवा पुनरुन्मज्जनेन पुनः नाम लक्ष्यसिद्धिः जायमाना अस्ति इति एतादृशः प्रसङ्गः यदि विज्ञातः भवति तर्हि तादृश पुनः प्रसङ्गविज्ञानात् तत्र नुम् अपि प्रवर्तते नाम विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति न सार्वत्रिकः नियमः पुनः प्रसङ्गविज्ञानं यदि उपस्थितं भवति तर्हि विप्रतिषेधे यद्बाधितं तद्बाधितमेव इति अयं नियमः तत्र उपस्थितः न भवति एवं खलु एषा काचित् परिभाषा एव वर्तते शुद्धेन्दुशेखरग्रन्थे पठ्यते अग्रे अपि अस्माभिः पठिष्यते कथयति अग्रे इति पुनः प्रसङ्गविज्ञानात् सिद्धमिति क्वचित् विप्रतिषेधेन बाधितस्य पुनरुन्मेषादामे कृते नपुंसकस्य झलचः इति नुम् निर्बाधः इति भावः नाम नुम् भवितुमर्हत्येव इति ततः सोर्लोप इति एवं किल मूले पश्यन्तु सोर्लोपः नाम अनड्वान् स इति अस्ति खलु स्थितिः अनड्वान् स तदेव कथयन्नस्ति व्याख्याता अपि अनड्वान् स इत्यत्र हल्ङ्यादिना इति शेषः नाम स इत्यस्य हल्ङ्याभ्यो दीर्घादिषु दिसुपृक्तं इत्यनेन सूत्रेण लोपः भवति एवं खलु अग्रे कथयति ननु कृते सुलोपे हकारस्य संयोगान्तलोपे नुमोनकारस्य पदान्तत्वात् एवं किल नाम सोर्लोपं कुर्मः कथयति सुलोपे हकारस्य संयोगान्तलोपे यः हकारः अस्ति तस्य संयोगान्तस्य लोपः इत्यनेन लोपं कुर्मः किम् अवशिष्टम् अनड्वान् इत्येव खलु अवशिष्टं कथयति संयोगान्तलोपे तस्य नकारस्य पदान्तत्वात् इदानीं यः नकारः लभ्यते सः पदस्य अन्ते भवति एवं खलु कथयति पदान्तत्वात् वसुस्रंसु ध्वंसऋणहान् दः इति दत्तं कुतो न स्यात् इत्यतः एकं सूत्रमग्रे पठिष्यते वसुस्रंसु ध्वंसऋणहान् दः तर्हि पश्यन्तु तत्र अनडुः इत्येव शब्दः पठितः वर्तते कथयति इति दत्तं कुतो न स्यात् नाम अयं यः हकारः वर्तते सः हकारः नैव नकारस्य नाम हकारात् पूर्वं यः नकारः वर्तते तस्य नकारस्य पदान्तत्वात् पदान्ते विद्यमानत्वात् वसुस्रंसु ध्वंसऋणहान् दः इति दत्तं कुतो नाम तस्य नकारस्य स्थाने दकारादेशः कुतो न भवति कुतो न स्यात् इत्यतः अतः कथयति इति किं कथयति नुं विधि सामर्थ्यात् वसुस्रंसु इति दत्वन्न एवं खलु नाम नुं विधानं कृतं वर्तते केन सावनडुः इत्यनेन वानवः अतः तद्विधानसामर्थ्यात् नाम नुं विधेः सामर्थ्यात् वसुस्रंसु ध्वंसऋणहान् दः इत्यनेन सूत्रेण दत्वन्न भवति एवं खलु नाम अनडुः इत्यत्र तत्र अनड्वान् इत्यत्र यः नकारः वर्तते तस्य नकारस्य स्थाने नुं न भवत्येव एवं खलु कथयति क्षन्तव्यं नुं भवति नकारस्य दत्वं न भवति नुं सामर्थ्यं नाम नुं विधानसामर्थ्यात् तस्य नकारस्य दत्वं न भवति अग्रे उच्यते तर्हि अनड्वाः इत्यत्र नुमभावे अपि अनड्वाः इत्यत्र नुमः अभावे सत्यपि हस्य दत्वेन एव
अनड्वाद् इति सिद्धेः नुम् विधिरनर्थकः अनर्थकः स्यात्। एवं खलु? यदि अत्र नुमः नस्य नत्वं स्यात् तर्हि अनड्वाः इति यः प्रयोगः अस्माभिः इति शब्दः मूलशब्दः यः वर्तते इत्यत्र नुमभावेपि, एवं खलु? नुमः अभावे सत्यपि हस्य दत्वेन एव, नाम तत्र अनड्वाः इत्यत्र यः हकारः वर्तते तस्य हकारस्य एव दकारविधानं कर्तव्यं। तर्हि साक्षादेव किमर्थमादौ नुम् आनेयः, नुमः अनन्तरं तस्य दकारः कर्तव्यः। तर्हि हस्य दत्वेन एव अनड्वाद् इति सिद्धेः नुम् विधिरनर्थकः स्यात्। तर्हि वृथा नुमं विधाय तदनन्तरं तस्य नकारस्य स्थाने दकारविधानं कर्तव्यम् इत्याद्यपेक्षया साक्षादेव तत्र अनड्वाः इति शब्दे यः हकारः तस्य स्थाने एव खलु दकारः वक्तुं शक्यते, वा न वा? नुम् विधिं कृत्वा पुनः तस्य दकारविधानम् इदं सर्वं गौरवाय खलु भवति। कथयति अतो नुमः नस्य दत्त्वं नेति विज्ञायते इति भावः इति। अतः नुमः सकाशात् लब्धः यः नकारः तस्य नकारस्य स्थाने दकारादेशः न भवति इति विज्ञायते। समीचीनम् इति कश्चन विचारः अत्र उक्तः वर्तते। अग्रे पश्यामः किम् उच्यमानम् अस्ति इति। अग्रे कथयति ननु अनड्वान् एवम्। अस्तु, अस्याः पङ्क्तेः आरम्भं कुर्मः। ततः पूर्वम् एषा पङ्क्तिः यदुक्तं किं सोर्लोपः तदनन्तरं नुम् विधिसामर्थ्यात् वसुस्रंसु इति दत्तं न, सा पङ्क्तिः अस्माभिः सम्यक्तया अत्रैव अवगन्तव्या भवतु। इतः अग्रे कथयति ननु अनड्वान् हस् इत्यत्र, नाम प्रथमाविभक्तेः एकवचने एव अयं विचारः क्रियमाणः वर्तते। इत्यत्र सुलोपे, नाम सु इत्यस्य लोपः भवति, अस्य लोपे सति संयोगान्तलोपे च, संयोगान्तस्य लोपः इत्यनेन हकारस्य लोपः भवति इत्यर्थः। संयोगान्तलोपे च कृते नकारस्य प्रातिपदिकान्तत्वात्, नाम अयं नकारः प्रातिपदिकस्य अन्ते अपि अस्ति खलु, किञ्च पदान्तत्वाच्च पदत्वमपि अस्य वर्तते वा न वा? कथयति नलोपः प्रातिपदिकान्तस्य इति नलोपः किन्न स्यात् वा न वा? नलोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः भविष्यति, एवं किल? अतः तर्हि तत्र अनड्वा इत्येव रूपं सिद्धं भविष्यति। यथा शर्मा, सुदामन्, सुदामा इति वत्, तर्हि अनड्वा इति रूपं भविष्यति। परन्तु अनड्वा इति रूपं तु न भवति, दुष्टं रूपं तद्। अनड्वान् इत्येव प्रथमाविभक्तेः एकवचने निष्पन्नं रूपम् अपेक्षितं वर्तते, एवं खलु? तर्हि इदम् अत्र अयं कश्चन पक्षः उपस्थाप्यते, एवं खलु? अग्रे कथयति न च नुम् विधिसामर्थ्यात् नात्र लोपः इति वाच्यं। नाम यथा अस्माभिः दत्त्वं न भवति, वसुस्रंसु ध्वंसु नुडहान्तः इत्यनेन दत्त्वं न भवति। कुतः? नुम् विधिसामर्थ्यात्। तद्वत् प्रकृतेपि वदामः नुम् विधिसामर्थ्यात् न लोपः प्रातिपदिकान्तस्य इति न भवति इति न वाच्यम् इत्येवं नलोपविषये अपि वक्तुं वयं न शक्नुमः। कुतः? कथयति नलोपाभावस्थले सम्बुद्धौ, नाम नलोपः यत्र न भवति, क्व सम्बुद्धौ हे अनड्वन् इत्यत्र, हे अनड्वन् इति प्रयोगः अग्रे साधयिष्यते। नुम् विधेश्चरितार्थत्वात्, नाम तत्र नुम् विधिः यः वर्तते सः चरितार्थो भवति। कुतः? कथं चरितार्थः भवति? नाम नुम् विधेः प्रयोजनं भवति। कथं भवति? नाम तत्र नकारः अपेक्षितः, हे अनड्वन्, यद्यपि प्रथमाविभक्तेः एकवचने अपि अपेक्षितः। कथयति तत्र नङि सम्बुद्ध्योः इति नलोपप्रतिषेधात् इत्यतः, तत्र नङि सम्बुद्ध्योः इत्यनेन सूत्रेण
नकारलोपः यः प्राप्यमाणः भवति तस्य नकारलोपस्य प्रतिषेधः उच्यते, निषेधः उच्यते इत्यर्थः। इत्यत आह किमाह संयोगान्ते इति। तर्हि काचित् अन्या युक्तिः अत्र प्रदर्श्यमाना वर्तते, येन न लोपः प्रातिपदिकान्तस्य इत्यनेन प्रथमाविभक्तेः एकवचने प्राप्यमाणस्य नकारलोपस्य निवृत्तिः स्यात्। एवं खलु? तर्हि का सा युक्तिः? तत्रैव इङ्गितं कुर्वन्नस्ति व्याख्याता संयोगान्तस्येति। मूले पश्यामः। संयोगान्तलोपस्य असिद्धत्वात् न लोपो नः। एवं खलु? वयं जानीमः त्रिपाद्यां संयोगान्तस्य लोपः इति परशास्त्रं भवति। न लोपः प्रातिपदिकान्तस्य इति संयोगान्तलोपापेक्षया पूर्वशास्त्रत्वं भजते। अतः पूर्वं प्रति परस्य असिद्धत्वं भवति। अस्माभिः अनड्वान् ह इत्यत्र हकारस्य लोपः संयोगान्तस्य लोपः इत्यनेन सूत्रेण कृतः वर्तते। समीचीनम्। अतः तदेव कथयति व्याख्याता अग्रे। हकारलोपस्य असिद्धत्वे सति, नाम संयोगान्तस्य लोपः इति यत् सूत्रं वर्तते तस्य असिद्धत्वे सति नकारस्य प्रातिपदिकान्तत्वाभावात्, नाम यः नकारः वर्तते सः नकारः प्रातिपदिकस्य अन्ते न लभ्यते। न लोपः प्रातिपदिकान्तस्य इति सूत्रम् एतं नकारं प्रातिपदिकस्य अन्ते न पश्यति वा न वा? न लोपः प्रातिपदिकान्तस्य इति सूत्रं तु प्रातिपदिकस्य अन्ते हकारमेव पश्यति। यतोहि हकारलोपः एव न ज्ञायते केन? न लोपः प्रातिपदिकान्तस्य। कुतः? यतोहि न लोपः प्रातिपदिकान्तस्य इत्यतः अनन्तरं यत् सूत्रं वर्तते संयोगान्तस्य लोपः तस्य असिद्धत्वं वर्तते, तन्नास्ति इत्येव अर्थः। एवं किल? कथयति हकारलोपस्य सिद्धत्वे सति नकारस्य प्रातिपदिकान्तत्वाभावात् पदान्तत्वाभावात् च न लोपो नेत्यर्थः। नाम न लोपः न भवति, नकारस्य लोपः न भवति इत्यर्थः इति अर्थः अत्र अस्माभिः ज्ञातव्यः। सम्यक्। इति अत्र अपि उपस्थापितः पूर्वपक्षः युक्त्या तस्य समाधानं कृतम्। अग्रे कथयति अनड्वान् इति। कथयति अनडुः स्, नाम एतावत्पर्यन्तम् अस्माभिः एतद् प्रथमाविभक्तेः एकवचने यत् पदं वर्तते अनड्वान् इति अनडुः शब्दस्य तद्विषये एतावता अस्माभिः चर्चा कृता वर्तते प्राधान्येन। कुतः आरभ्य चतुरण्डोः रामदात्तः सामनडुः इति एतस्मिन् सूत्रद्वये व्याख्यायां च। कथयति अनडुः स् इति स्थिते आम् अर्थात् चतुरण्डुः रामदात्तः, यण् अर्थात् डु अत्र यण् भवति, ड्वा इति आयते इति आगच्छति खलु, लभ्यते खलु। अतः नुम् एवं खलु, तत्र सावनडुः इत्यनेन नुम् भवति। सुलोपः हल्ङ्यादिना अर्थात् हल्ङ्याभ्यो दीर्घः सुतिस्वृतं हलित्यनेन सोर्लोपः भवति। संयोगान्तलोपश्च तद् हकारस्य संयोगान्तस्य लोपः इत्यनेन लोपः भवति। अनड्वान् इति रूपं तत्र सिद्धं भवति इति अत्र प्रथमाविभक्तेः एकवचनस्य रूपम् एतावता अस्माभिः साधितं वर्तते। सम्यक्। इतः अग्रे तत्र सम्बुद्धि एकवचने विचारः क्रियमाणः वर्तते। सम्बुद्धेः विषये अपि उक्त्वा, अर्थात् सम्बोधनरूपम् अपि उक्त्वा ततः परमेव अयं तत्र ग्रन्थकारः नाम व्याख्याता अथवा ग्रन्थकारः द्विवचने बहुवचने च प्रवेक्ष्यति। नाम द्विवचनस्य प्रथमाविभक्तेः द्विवचनस्य प्रथमाविभक्तेः बहुवचनस्य अथवा द्वितीयाविभक्तेः द्विवचनस्य प्रथमाविभक्तेः वा द्विवचनस्य विशेषं कथयिष्यति। आदौ सम्बोधनविषये कथयन्नस्ति। कथयति
अथ हे सम्बुद्धौ हे अनडुः स क्षन्तव्य अथ हे सम्बुद्धौ इति न अथ सम्बुद्धौ नाम सम्बुद्धौ का स्थितिः अस्ति स्थितिं दर्शयति किं कथं हे अनडुः स इति स्थिते नाम इत्यवस्थायां स्थितौ चतुरणुडोः रामुदात्तः इति यत् सूत्रं वर्तते इत्यामागमे सति नाम चतुरणुडोः रामुदात्तः इत्यनेन आमागमः प्राप्तः भवति परन्तु अत्र आमागमः नापेक्षितः आमागमापेक्षया अत्र अमागमः अपेक्षितः वर्तते यतोहि तत् इष्टं रूपम् अमि सति एव लप्स्यते आमागमे तन्नैव लप्स्यते इति कथयति इत्यामागमे प्राप्ते सूत्रमारभ्यते अं सम्बुद्धौ इत्यस्ति तत्र सूत्रे अस्मिन् अम् इति एकः शब्दः वर्तते सोऽयं शब्दः प्रथमाविभक्तेः एकवचनान्तः वर्तते सम्बुद्धौ इति सप्तम्यन्तं वर्तते सप्तमीविभक्तेः एकवचनान्तं पदं भवति आहत्य सूत्रे द्वे पदे स्तः अम् इत्येकं सम्बुद्धौ इति च अपरं पदं भवति एवं किल किम् अत्र अनुवर्तते इति चेत् वयं पश्यन्तः स्मः यत् साक्षात् तत्र चतुरणुडोः रामदात्तः इति सूत्रसमनन्तरम् एव इदं सूत्रम् अष्टाध्याय्यामपि पठितं वर्तते सम्यक् तर्हि तत्र प्रकृतसूत्रं प्रति चतुरणुडोः रामदात्तः इत्यस्मात् सूत्रात् चतुरणुडोः इत्यनुवर्तते कः तर्हि सूत्रस्य अर्थः नाम अं सम्बुद्धौ इत्यस्य व्याख्यातारं पश्यामः चतुरणुडोः इत्यनुवर्तते तदा चतुरणुडोः इति अमोमकारः इति नाम मूले पश्यामः चतुरणुडोः अं स्यात् सम्बुद्धौ नाम अनयोः अमागमः भवति कदा यदा सम्बुद्धिः परतः भवति तदा सम्यक् कथयति अमोमकारः इति मित्वात् अन्त्यात् अचः परः नाम अम् इत्यत्र यः मकारः वर्तते सः तु इति संज्ञकः वर्तते अतः अयं मित् वर्तते यदि तर्हि मितजोऽन्त्यात् परः इति परिभाषा अत्र आगत्य तिष्ठति एवं खलु कथयति हे अनड्वन्निति नाम अनडु अह अनड्वः इति अत्र सिद्धिः जायते एवं किल तदेव अम् अर्थात् अमागमः केन अं सम्बुद्धौ यण् अर्थात् यण् भवति डु अनयोः मध्ये यण् भवति नुम् प्रकृते नुमे अपि पर्याप्तः अवसरः अस्ति यतः तस्य निमित्तानि सर्वाणि अत्र वर्तन्ते केन तत्र सावनुडुः अस्य नुं स्यात् सौ अतः सौ प्रत्ययोपि परतः वर्तते संयोगान्तलोपश्च नाम संयोगान्तस्य लोपः इत्यनेन अत्र यः हकारः वर्तते तस्य हकारस्य लोपः क्रियते अतः अनड्व न अनड्वन् इति रूपं च अत्र सिद्धं भवति हे अनड्वन् इति सम्बोधने रूपं लब्धं भवति अतः अनड्वान् इति तु सामान्यतया रूपं सम्बोधने तावत् हे अनड्वन् इत्येव रूपं तत्र भवति अयं कश्चन विशेषः अस्ति अत्र प्रक्रियागतः बुद्धौ स्थापनीयः कथयति तदनन्तरम् अनड्वाहौ इति इदानीं सम्बोधन एकवचनं सम्पन्नम् इदानीं सम्बोधनद्विवचनं वा भवतु प्रथमाद्विवचनं वा भवतु तत्र सम्बोधनद्वितीया वा भवतु प्रसक्तिं सम्बोधनद्वितीया वा भवतु प्रथमाद्वितीया वा भवतु द्वितीया वा भवतु क्षन्तव्यं द्वितीया विभक्तेः द्विवचनं वा भवतु क्षन्तव्यः
सम्यक् उक्तं खलु मया। प्रथमाविभक्तेः द्विवचनं वा भवतु, सम्बोधनप्रथमायाः द्विवचनं वा भवतु, द्वितीयाविभक्तेः वा द्विवचनं भवतु, अनड्वाहौ इत्येव रूपम्। अतः कथयति व्याख्याता, अनड्वाहौ इति सर्वनामस्थानत्वात् आम्, नुं तु न तस्य सावेव विधानात्, नाम अत्र नुं विधानस्तु न भवति, आं तु भवितुमर्हति, नुं कुतो न भवति, यतोहि तस्य सुप्रत्ययपरतः एव विधानं भवति इति। अतः तत्र तृतीयाविभक्तेः एकवचने तत्र यद्रूपं भवति तद्रूपम् अस्माभिः नैव, तृतीया नास्ति, द्वितीयाविभक्तेः द्विवचने अनड्वाहौ इति रूपं भवति। अतः अनड्वाह औ अनड्वाहौ इत्येव च मूले दत्तम् अस्ति, अनड्वाहौ। तर्हि प्रथमा द्विवचनं सम्बोधनद्विवचनं, द्वितीयद्विवचनम् अनड्वाहौ सर्वत्र समानं वर्तते। बहुवचने अनड्वाहः इति। तत्र जस् भवति, जसः अस् इति अवशिष्यते, अतः अनड्वाहः इति रूपं सिद्धं भवति। व्याख्यात्रा उक्तम् अनड्वाहौ इति सर्वनामस्थानत्वात्, नुं तु न तस्य सावेव विधानात्, सौ एव नुं भवति इति। अनडुहः शसादावचि अविकृत एव अनडुहः शब्दः इति भावः। नाम शस् प्रत्ययः यदा परतः भवति तदा अयम् अनडुः विकृतः एव भवति, नाम नैव अविकृतः एव भवति, नाम अस्य किमपि परिवर्तनं नास्ति। तथापि अस्माभिः अत्र अन्यानि अपि रूपाणि अस्य शब्दस्य वर्तन्ते द्रष्टव्यानि। अतः अग्रे तृतीयां विभक्तिं स्वीकुर्मः। तत्र तृतीयाविभक्तेः एकवचने तत्र प्रयोगः भवति अनडुहा इति। अत्र तु अधिकं कार्यं नास्ति। अनडुः इति मूलशब्दः, ततः आ नाम टा इत्यस्य आ इति यः अवशिष्टः भवति सः प्रकृत्या सह मेलनीयः अनडुहा इति रूपं सिद्धं भवति। निमित्ताभावात् आमागमः न भवति, अमागमः न भवति, तावदेव। तदेव व्याख्यात्रापि उक्तं, शसादौ अविकृतः एव अनडुः शब्दः इति भावः। नाम शसादौ शसादिपरतः अत्र यः कोऽपि विकारः नास्ति। शसादौ अचि, हलिपरतः तु कश्चन विकारः अस्ति, नाम किञ्चन परिवर्तनम् अत्र अस्ति। हलादिविभक्तौ परतः किं परिवर्तनं तत्तु अस्माभिः अधुना द्रक्ष्यते, परन्तु इतः अग्रे टा ङे ङसि ङस् ङि आम् एतेषु परेषु अनडुः इति शब्दः यथावत् तिष्ठति, यथा अस्ति तथैव तिष्ठति, तत्र परिवर्तनं यत्किमपि न भवति। समीचीनम्। अतः तत्र कथयति अग्रे, भ्यामादौ हलिविशेषम् आहा, नाम भ्यामादौ परतः भ्याम्भिस् सुप् एते ये वर्तन्ते, हलादयः नाम इमाः हलादयः विभक्तयः याः वर्तन्ते, आसु परासु तत्र कश्चन विशेषः वर्तते। अतः सूत्रं तत्र उच्यते। सद्यः एव अस्माभिः व्याख्यायां यत् सूत्रं तत्र प्रसङ्गवशात् अत्र श्रुतम् आसीत्, तत् सूत्रम् अधुना वयं साक्षादेव पठन्तः स्मः। सूत्रं भवति एवं, वसुस्रंसु ध्वंस्वर्णुहान्दः इति। एवं किल। सूत्रस्य पदच्छेदः द्रष्टव्यः। तत्र वसुस्रंसु ध्वंस्वर्णुहाम् इति एकं पदं भवति। षष्ठीविभक्तेः बहुवचनं, बहुवचनान्तम् इदं भवति। दः इति द्वितीयं पदं भवति, विधीयमानं प्रथमान्तम् इदं पदं भवति। ततः विग्रहः कर्तव्यः। वसुश्च स्रंसुश्च ध्वंसुश्च अनडुः च। वसुस्रंसु ध्वंस्वनडुहः प्रथमाविभक्तेः बहुवचने, तेषां वसुस्रंसु ध्वंस्वनडुहां
एवं तत्र कथयति वसुः प्रत्ययः सूत्रे वसुः इत्यनेन प्रत्ययः ग्राह्यः भवति। कथयति तेन तदन्तं गृह्यते। प्रत्ययः यदि गृहीतः तर्हि प्रत्ययग्रहणे तदन्ताः ग्राह्याः इति वयं जानीमः। अतः वसुप्रत्ययान्तः शब्दः अत्र ग्राह्यः। कथयति स्रंसु ध्वंसु अवस्रंसने इति धातुः। स्रंसु इति धातुः वर्तते कश्चन, ध्वंसु इत्यपि कश्चन धातुः वर्तते। अवस्रंसनार्थे एतद् धातुद्वयं भवति, तदत्र गृहीतं वर्तते। चतुर्थः च विषयः भवति यः अस्माभिः पठ्यमानः एव अस्ति, अनडुः इति शब्दः। एवं खलु। एवं रीत्या पदच्छेदं नाम पदे अपि किं किं वर्तते इति परिचाय्य ततः परं किं किम् अनुवर्तते इति कथयति व्याख्याता। सजुषोरुः इत्यतः सः इति लुप्तषष्ठीकम् अनुवृत्तम्। एवं किल। तेन वसुर्विशेष्यते। सः इति यदनुवर्तते तेन वसुः इति विशेष्यते, अतः तदन्तविधिः तत्र भवति इति कथयति। सान्तत्वं स्रंसु ध्वंसोर्न विशेषणम्। एवं खलु। नाम ससजुषोरुः इत्यस्मात् सः इत्यस्य अनुवर्तनं यद्भवति तद् वसु इत्यत्र यः सकारः वर्तते तस्य तेन सकारेण सह सम्बध्यते। वसुशब्दः सकारान्तः इति अर्थः लभ्यते। मूले अपि अयमर्थः वक्ष्यते। परन्तु इदं सान्तत्वं नाम स्रंसु ध्वंसोर्न विशेषणं। नाम स्रंसु इत्यस्य अपि उकारस्य इतसंज्ञां विधाय स्रंस् इत्येव नाम सकारान्तता एव अवशिष्यते। ध्वंसु इत्यत्रापि विद्यमानस्य उकारस्य इतसंज्ञां विधाय सकारान्तता एव लभ्यते। सकारान्तत्वम् अनयोः वर्तते, तथापि ससजुषोरुः इत्यतः सः इति यद् अनुवर्तते तेन सह अनयोः द्वयोः सम्बन्धः नास्ति। कुतः? यतः अव्यभिचारः अस्ति, अत्र यः कोऽपि व्यभिचारः नास्ति। एवं किल। तर्हि व्यभिचारो नाम व्यभिचारेण अत्र किं विवक्षितं नाम स्रंसु ध्वंसु इत्यनयोः यः सकारः वर्तते तस्य सकारस्य नाम एतौ धातु यौ वर्तेते तौ सकारान्तौ एव भवतः। तर्हि प्रश्नः जायेत, किं भोः वसु प्रत्ययान्तः यः शब्दः भवति सः सकारान्तो न भवति वा इति चेत् भवति, परन्तु तथापि क्वचित् कस्याञ्चित् अवस्थायां सः सकारः सकारान्तः न तिष्ठति। तत्र प्रक्रियान्तरम् अथवा स्थलान्तरे सः सकारः वर्णान्तरत्वं प्राप्नोति। अतः सः सकारः नाम वसुशब्दस्य सः सकारः तदैव दत्त्वं प्राप्नोति यदि सः सकारान्तः अस्ति, नान्यथा इति अचिरेण अग्रे इतोपि चर्चा करिष्यते अस्मिन् विषये। परन्तु स्रंसु ध्वंसु अनयोः सकारस्तु सर्वदापि सकारावस्थायामेव भवति। तत्र व्यभिचारः यः कोऽपि नास्ति। व्यभिचारः नाम तस्य स्थाने दत्तविधानात् पूर्वं यत्किमपि वर्णान्तरं न प्राप्नोति। अतः तयोः सकारान्तत्वे यः कोऽपि व्यभिचारः नास्ति, नाम तत्र यः कोऽपि क्लेशः एव नास्ति। अतः तत्र सकारविशेषणत्वेन प्रयोजनं यत्किमपि नास्ति। तस्य सम्बन्धः वसु इत्यत्र एव वर्तते। अस्मिन् विषये वक्ष्यते, अग्रे वक्ष्यते, प्रत्युदाहरणे वक्ष्यते। सान्तः इति किम् इति यदा वक्ष्यते तदा। सद्यः तु वयं सूत्रार्थमेव चिन्तयन्तः स्मः। अग्रे कथयति नाप्यनडुहः नाम सान्तत्वम् अनडुः इत्यस्यापि विशेषणं न भवति। ससजुषोरुः इत्यस्मात् सः इति यदस्माभिः स्वीक्रियते अनुवृत्य। कुतः इति चेत् कथयति असम्भवात्।
नाम सम्भव एव न भवति। अतः वा न वा? हकारान्तः सः कथं वा सकारान्तत्वेन विशेषयितुं शक्यते इति भावः। कथयति अग्रे किं किम् अनुवर्तते इति कथयति। पदस्य इत्यधिकृतं बहुवचनान्तत्वेन विपरिणम्यते। एवं किल। पदस्य इति अधिकारसूत्रम् एकवचने, परन्तु अत्र बहुवचनान्ततया तस्य स्वीकारः भवति, अनुवर्तनं भवति इति भावः। कथयति अलोन्त्यस्य इति तदन्तस्य भवति इति। एवं खलु। नाम एतेन सूत्रेण यदुच्यमानं वर्तते, यः आदेशः उच्यमानः वर्तते दकारादेशः, सः अन्त्यस्य स्थाने भवति। कुतः? अलोन्त्यस्य इति परिभाषा तत्र आगत्य उपतिष्ठते। अतः समीचीनं। कथयति फलितमाह। नाम एतावत् सर्वं विचार्य वयं सूत्रार्थं यत् प्राप्नुमः तत् सः सूत्रार्थः एवं वर्तते। सान्तेत्यादिना मूले पश्यन्तु। सान्तवस्वन्तस्य, नाम सान्तञ्चैतत् वस्वन्तञ्च, नाम वसुप्रत्ययान्तं यत्किमपि प्रातिपदिकं तद् यदि सकारान्तम् अस्ति तादृशस्य एव सान्तवस्वन्तस्य संस्वादेश्च, नाम स्रंसु इति धातुः यः वर्तते, ध्वंसु इति धातुः यः वर्तते, अनडुः इति च यः शब्दः वर्तते, एतेषां दः स्यात् पदान्ते। एतेषाम् अन्तिमः यः वर्णः वर्तते तस्य स्थाने दकारः इति आदेशः भवति यदि एते पदान्ते वर्तन्ते तर्हि। पदान्ते इति पदस्य इति एतेन तत्र अर्थः लभ्यते। एवं खलु। अग्रे कथयति यथासम्भवं ऋत्वढत्वयोरपवादः इति। नाम वस्वन्तस्य स्रंस् ध्वंस् इत्येतेषां तु ससजुषोरुः इत्यनेन ऋत्वं प्राप्तं भवति। तद् ऋत्वं प्रबाध्य प्रकृते दत्वं प्रवर्तते, नाम ऋत्वस्य अयमपवादः भवति। किञ्च अनडुः इत्यत्र हकारान्तत्वं वर्तते इति कृत्वा होढः इत्यनेन सूत्रेण तत्र ढत्वं प्राप्नोति। तद् ढत्वमपि प्रबाध्य प्रकृते दत्वं प्रवर्तते, नाम दकारादेशः प्रवर्तते इति भावः। एवं खलु। अग्रे कथयति रूपं, नाम उदाहरणं, यस्य उदाहरणस्य चर्चा अधुना जायमाना वर्तते तद्विषये कथयति। किम्? अनडुभ्याम् इति। अनडुःभ्याम् इति स्थितौ कथयति स्वादिषु सर्वनामस्थाने इति पदत्वादिति भावः। स्वादिषु सर्वनामस्थाने इत्यनेन सूत्रेण भ्यामि परतः अनडुः इत्यस्य पदत्वं वर्तते। अतः अस्य पदस्य अन्ते हकारः लभ्यते। अस्य हकारस्य प्रकृतसूत्रेण वसुसरन्सु ध्वंसुनुडहान्दः दकारादेशः भवति। अतः अनडुद्भ्याम् इति रूपं तत्र सिद्धं भवति। समीचीनम्। अग्रे कथयति इत्यादि इति मूले पश्यन्तु। अनडुद्भ्याम् इत्यादि इत्यनेन शब्देन अन्यानि अपि रूपाणि यानि अत्र सम्भवन्ति तानि सर्वाणि अपि सम्पन्नानि। तेषु नास्ति भिन्नः विषयः अथवा भिन्ना प्रक्रिया। एवं किल। तर्हि बहुवचने भिसि परतः अनडुद्भिः दत्वे सति, चतुर्थी विभक्तेः एकवचने अनडुहे इति रूपं भविष्यति। तद् पूर्वं वक्तव्यं व्याख्यात्रा, पश्चात् अनडुभ्यः इति वक्तव्यम्। एवं खलु। अस्तु। हलादीनादौ एव कथयन्नस्ति। तदनन्तरं नाम हलादिप्रत्यये परतः रूपाणि आदौ एव कथयित्वा तदनन्तरम् अजादिप्रत्यये परतः यथा रूपाणि भवन्ति तानि क्रमशः उक्त्वा समापयन्नस्ति इति क्रमः तेन आश्रितः। अस्तु, भवतु नाम। वयं चतुर्थीविभक्तेः एकवचनमादौ पश्यामः। तत्रापि
तन्नाम परतः अजादिविभक्तिः वर्तते, अतः पदसंज्ञा न भवति। कुतः? भसंज्ञया पदसंज्ञायाः बाधात्। अतः अनडुहे इत्येव रूपं। द्विवचने अनडुभ्यां, बहुवचने अनडुभ्यः भवति। यद्व्याख्यात्र अनडुहे इत्यतः पूर्वम् उक्तं व्याख्यायां। समीचीनं। चतुर्थी विभक्तिः एषा। पञ्चम्याम् एकवचने अनडुहः इति रूपं भवति। द्विवचने अनडुभ्यां, बहुवचने अनडुद्भिः, एवं किल। षष्ठीविभक्तेः एकवचने अनडुहः तद्रूपं पुनः एकवारं लिखन् अस्ति व्याख्याता। अनडुहः द्विवचने द्विवचनस्यापि रूपं लिखति। यतः ओस् परतः वर्तते, अतः दत्वन्न भविष्यति। अनडुहोः इत्युक्तम्। अनडुहां बहुवचने आमि परतः अनडुहाम् इत्येव रूपम्। सप्तमी विभक्तेः एकवचने अनडुहि, द्विवचने अनडुहोः, बहुवचने तु कथयति दत्वे। अर्थात् वसुस्वरंसु ध्वंस्वनुडहान्दः इत्यनेन सूत्रेण हकारस्य स्थाने दकारादेशः भवति। अनडुद् सु, सु अर्थात् सुप् इत्यस्य लब्धः यः सु कथयति दत्वे। खरिच इति चर्त्वं, खरिच इत्यनेन सूत्रेण चर्त्वं विधीयते इति भावः। एवं खलु। तर्हि अनडुद् सु खरिपरझलाञ्चरः स्युः इति नियमेन दकारस्य स्थाने चर्वर्णः तकारः अत्र उपलब्धः भवति। अतः अनडुत् सु अनडुत्सु इति रूपं तत्र सिद्धं भवति। समीचीनम् इति कश्चन विशेषः अत्र भवति अनडुः इति शब्दस्य रूपेषु। सम्बोधनस्य तु रूपाणि अस्माभिः उक्तान्येव। हे अनड्वन् अं सम्बुद्धौ इति सूत्रं यदा पठितं तदा हे अनड्वाहौ, हे अनड्वाहः। समीचीनम्। अतः वृषभार्थे अयं शब्दः अस्माभिः विशिष्टः साधितः। हकारान्तेषु च काचित् विशिष्टा व्यवस्था एषा अस्माभिः ज्ञाता। इदानीं प्रकृते प्रत्युदाहरणम् अथवा पदप्रयोजनम् अथवा दलप्रयोजनं चिन्त्यमानं वर्तते। किं? व्याख्याता इङ्गितं करोति। सान्ते इति किमिति मूले पश्यन्तु। सान्तः इति किं? विद्वान् इति। सान्तः इति कुतः, सान्तः इति कुतः उच्यते? एवं किल। तत्र कथयति वसोरपि सान्तत्व अव्यभिचारात्। प्रश्नः, मम अयं प्रश्नः कुतः उपयुज्यते? यद्भोः वस्वन्तः अपि सकारान्तः एव भवति खलु, एवं खलु। तर्हि तदर्थं विशेषेण सान्तस्य वस्वन्तस्य इति कथनस्य कः आशयः? किमर्थमेवं पृच्छ्यते? एवं खलु। कथयति विद्वान् इति तत्र कथयति, प्रयोजनं कथयति विद्वस् अर्थात् विद्वस् इति शब्दः वसुप्रत्ययान्तः भवति। विदेश्चतुर्वसुः इति अग्रे पठिष्यते। विद् शब्दात् शत्रुप्रत्ययः यः भवति तस्य स्थाने वसु इति आदेशः भवति, तस्य वस् इति अवशिष्यते। समीचीनं। तत्रैव कथयति विद्वस् स् इति स्थिते अत्वसन्तस्य चाधातोः एवं इति सूत्रेण दीर्घे विद्वास् स इति स्थितिः जायते। उगितिजाम् इति नुमि विद्वान्नस इति स्थितिः जायते। सुलोपे अर्थात् हल्ङ्यादिना सोर्लोपः क्रियते, विद्वान्नस् इति जायते। संयोगान्तलोपे नाम संयोगस्य अन्ते यः सकारः वर्तते तस्य लोपः जायते, विद्वान् इति रूपम् उपलभ्यते। समीचीनं। कथयति अत्र वसोः सकारान्तत्वाभावात् न दत्वम् इति भावः। एवं किल। अत्र वसु विद्वान् इत्यत्र पश्यन्तु। इदानीं वसुप्रत्ययः नास्ति अन्ते इति वक्तुं न शक्नुमः वा न वा? तस्य नुमागमः कृतः, तस्य सकारः गतः वर्तते एकः, एवं किल। वसुप्रत्ययः अस्ति अत्र, तस्य सकारः एकः नास्ति,
एकदेशविकृतमनन्यवत् वसु एव अस्ति, परन्तु वसुप्रत्ययः अस्ति, तस्य सकारः नास्ति, सकारस्य अभावे अयं वसुप्रत्ययः अथवा वसुप्रत्ययान्तः अयं विद्वान् इति यः भागः अथवा यत् पदम् अस्माकं सविधे लब्धं वर्तते तस्य सकारान्तत्वं नास्ति। एवं खलु? यदि तु तत्र सान्तत्वम् अथवा ससजुषोरुः इत्यस्मात् सः इति अनुवर्त्य वस्वन्तस्य कृते सान्तत्वम् इति विशेषणं न दद्मः, एवं खलु? तर्हि वस्वन्तं तत्पदं किमन्तं वा जायेत, यथा अधुना नकारान्तता लब्धा वर्तते, तर्हि यत्किमप्यन्तस्य तस्य दकारादेशः भविष्यति। तर्हि विद्वान् इति रूपं न भविष्यति, विद्वाद् इति रूपं भविष्यति, अनिष्टं रूपं भविष्यति। अत एव तत्र युक्त्या वृद्धैः ससजुषोरुः इत्यतः सः इत्यस्य अनुवर्तनं क्रियते, तस्य च वस्वन्तेन सह सम्बन्धः स्थाप्यते इति भावः। एवं खलु? इति इदम् उदाहरणं, नाम प्रत्युदाहरणं, नाम दलप्रयोजनं, नाम सान्तत्वं कुतः उच्यते एतद् अत्र सम्यक्तया अवगन्तव्यं। यतः विद्वत्शब्दनिरूपणावसरे अयं सिद्धान्तः पुनः समुपस्थितः भवेत्। अतः अस्तु, तदा तावता यदि विस्मृतं चेदपि प्रसङ्गवशात् पुनः स्मृतं भविष्यति, क्लेशो नास्ति, तथापि वर्तमाने तु सम्यक्तया अवगन्तव्यम् इति। अस्तु, अग्रे उच्यते, व्याख्याता अग्रिमं विषयं प्रति तत्र इङ्गितं करोति। स्रस्तं ध्वस्तमिति, तत्र मूले पुनः प्रत्युदाहरणम् अथवा दलप्रयोजनम् उच्यमानं वर्तते। पदान्तः इति किम् इत्युच्यते किल? न, पदान्तः इति कुतः उच्यते? स्रस्तं ध्वस्तम् इति कथयति, क्तप्रत्ययान्तम् इति, नाम स्रस्तम् इति ध्वस्तम् इति इत्येतद्वयं क्तप्रत्ययान्तं भवति। कथयति, अत्र पदान्तत्वाभावात् स्रंसु धातोः, स्रंस् इति यः धातुः वर्तते ततः क्तान्तः अयं प्रयोगः भवति। किं? स्रस्तं। ध्वंसु इति शब्दस्य ध्वस्तम् इति भवति। सम्यक्? कथयति, नाम स्रस् त ध्वंस् त स्रंस् इत्यत्र अत्रापि नाम यः नुम् श्रूयते खलु, नाम अनुस्वारत्वेन स्रंसु ध्वंसु इत्यत्र, सः वस्तुतः नकारात् लब्धः अनुस्वारः वर्तते, तस्यापि लोपः भवति। सा प्रक्रिया अग्रे पठिष्यते अस्माभिः। तत्र क्तप्रत्यये परतः स्रस् इत्यस्य सकारस्य तत्र दत्वं न भवति। कुतः? पदस्य अन्ते नास्ति, अतः पदान्तत्वं खलु अपेक्षितं वा न? पदान्तत्वे सत्येव इदं प्रवर्तते। एवं खलु? अतः क्तप्रत्यये परतः सकारस्य अस्य दकारः भवितुं नार्हति। ध्वंसु इत्यस्मात् अपि क्तप्रत्यये परतः ध्वस् इत्यस्य सकारस्य दकारः भवितुं नार्हति। सः सकारः तथैव तिष्ठति। अतः स्रस्ता स्रस्ता ध्वस्ता ध्वस्ता विभक्तिकार्ये कृते स्रस्तं ध्वस्तम् इति रूपं भवति। किति परतः तत्र अनुनासिकलोपः भवति, नाम नकारस्य अनुस्वारस्य लोपः भवति। तं विधानं वयम् अग्रे पठिष्यामः। सम्यक्? कथयति, विद्वांसौ अनड्वाहौ इत्याद्यपि प्रत्युदाहार्यम्। एवं खलु? विद्वांसौ इति वर्तते,
वा न वा। प्रकृते यः विद्वांस् सकारः वर्तते सः पदस्य अन्ते नास्ति। यथा पदसंज्ञायाः भत्वेन भसंज्ञया बाधः कृतः वर्तते। सम्यक्। अतः तत्रापि दत्तुं न भवति, अथ विद्वांसौ इति तथैव तिष्ठति। अनड्वाहौ, अनडुः शब्दात् द्विवचने अनड्वाह औ इत्यत्रापि हकारस्य दकारः न भवति। कुतः? पदत्वं नास्ति, पदत्वस्य भत्वेन बाधः अत्र वर्तते। अतः एतद्वयमपि अत्र प्रत्युदाहार्यम्। एतद्वयस्यापि अत्र प्रत्युदाहरणं स्वीकर्तव्यं, प्रत्युदाहरणम् अस्माभिः चिन्तनीयम् इति भावः। वस्वन्तस्य वस्तुतः उदाहरणमत्र किं भवति? विद्वद्भ्याम्। एवं खलु। भ्यामि परतः वस् इत्यस्य नाम वस्वन्तस्य विद्वस्शब्दस्य सकारः तथैव तिष्ठति। तत्र तस्य प्रकारान्तरेण अथवा अन्यवर्णान्तत्वं न लभ्यते। यथा विद्वान् इति एकवचने चिन्तितम्। एवं खलु। विद्वान् विद्वद्भिः इति भवति। एवं किल। स्रंसु इत्यस्य वस्तुतः उदाहरणम् उखासृद्भ्याम् इति अस्ति, तद् अग्रे पठिष्यते। उखासृद्भ्याम्, उखासृद्भिः। धंसु इत्यस्य पर्णध्वद्भिः, पर्णध्वद्भ्याम् इत्यादीनि उदाहरणानि अत्र न दत्तानि वर्तन्ते, प्रकरणान्तरे तानि उदाहरणानि द्रक्ष्यन्ते। अतः प्रकृते तु प्रत्युदाहरणपूर्वकं काचित् स्पष्टता कृता वर्तते। अन्यथा अस्माकं मुख्यः विषयः तु अत्र हलन्तपुल्लिङ्गप्रकरणानुरोधेन हकारान्तः यः शब्दः अनडुः पुरतः उपस्थितः वर्तते तस्य प्रयोजनसिद्धिः वर्तते। सम्यक्। तर्हि विद्वांसौ अनड्वाहु इत्याद्यपि प्रत्युदाहार्यमित्युक्त्वा अत्रत्यं विषयम् उपसंहरति। इदानीम् अग्रिमः कश्चन हकारान्तः शब्दः अग्रे स्वीक्रियमाणः वर्तते, यत्र च कश्चन विशेषः वक्ष्यते। कथयति। अथ तुरासाह शब्दात् सोर्हल्ङ्यादिलोपे कश्चन शब्दः, कः शब्दः? तुरासाह इति शब्दः वर्तते। तुर उपपदे सति शहमर्षणे इति धातोः अयं शब्दः सिद्धः भवति। अग्रे वक्ष्यते। सद्यः साक्षात् शब्दं स्वीकुर्वन्नस्ति। तुरासाह इति हकारान्तः यः शब्दः इति शब्दात् सोर्हल्ङ्यादिलोपे नाम सुप्रत्ययः क्रियते, तस्य हल्ङ्यादिना नाम हल्ङ्याभ्यो दीर्घातसुतिस्य वृक्तं हलित्यनेन लोपः क्रियते। हस्य ढत्वे नाम तत्र यः हकारः वर्तते तस्य हकारस्य स्थाने ढकारादेशः कृतः भवति। कथयति। हस्य ढत्वे कृते विशेषमाह नाम विशेषं कथयति। तुरासाढ् इति खलु अस्माकं सविधे स्थितिः लब्धा वर्तते। हकारस्य ढत्वं केन? होढः इत्यनेन। तत्र विशेषमाह, तत्र विशेषं कथयति। सूत्रं वर्तते किं? सहेस्साडस्सः इति षत्वविधायकम् इदं सूत्रं भवति, मूर्धन्यादेशविधायकं। वयं पश्यन्तः स्मः अष्टमाध्यायस्य तृतीयपादस्य 55तमं सूत्रमिदं भवति। षत्वप्रकरणस्थम् इदं सूत्रं भवति। समीचीनं। सहेहे इति एकं पदमत्र भवति, षष्ठ्यन्तं, षष्ठीविभक्तेः एकवचनान्तम् इदं पदं भवति। साडः इति अपि षष्ठ्यन्तमेव भवति, षष्ठीविभक्तेः एकवचनान्तं पदं भवति। सः इति प्रथमान्तं पदं भवति। त्रीणि पदानि आहत्य अस्मिन् सूत्रे वर्तन्ते। अपदान्तस्य मूर्धन्यः इत्यतः मूर्धन्यः इति अनुवर्तते इति अग्रे वक्ष्यति ग्रन्थकारः। सम्यक्। इतोपि अत्र सूत्रार्थनिष्पत्तिविषये वक्तव्यम् अस्ति। वक्तव्यः कश्चन विषयः अस्ति। तं विषयं व्याख्याता कथम् उपस्थापयन् अस्ति, किञ्च एतत् सूत्रविषये कथयन् अस्ति, के च विशेषः
साः इति शब्दे वर्तन्ते तान् विशेषान् वयम् अग्रिमे पाठे द्रक्ष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे सप्तमः पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।